ॐ आरक्तेन शरीरेण रक्तान्तातललोचनः महाभोगकृताटोपशङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्र शिवपादारचने रतः महापापविषं हत वा शान्तिमाशू करोतु मे सुश्वेतेन तु देहेन श्वेते तुलापलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नामनागेन्द्रो रुद्रपूजापरो महान् महापापविषं हत शान्तिमाशु करोतु मे अतिपीतेन देहेन स्फुरद् भोगदसम्पदा तेजसा चातिदिप्तेन कृतस्वस्ति कलाञ्छनः नागरात्तक्षकः श्रीमान् नागकोट्यासमन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः अतिकृष्णेन वर्णेन स्फुटो मटकमस्तकः कण्ठे रेखा तपोपेता घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पा बलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुरकृताभासु गीवायां शुभलक्षणः ख्यातपद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरेकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्निः सर्वदा महापद्मो महानागो नित्यं पशुपतोरतः विनिरधूतविषम्भोरं शान्तिमाशू करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विश्वदर्प ग्रीवायामे करेखया शङ्खपालश्रिया दीप्तशिवापादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चरदार्थो कृतमस्तकः दीप्तभोगकृताटोप शुभदा लक्षलक्षतः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्यविषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा हे नागा सर्वसंस्थितः गिरिकन्दर्दुर्गेषु हे नागा भूमिसंस्थिताः पातालये स्थिता नागा सर्वेऽप्यन्ते समाहिताः रुद्रपादार्चनशान्तात् कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याकुमारिकाः शिवभक्तासु सुमनसा शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानम् कीर्तिनाच्छ्रवणादपि न ततं सर्पाभिहंसन्ति न भिषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः इति श्रीनागशान्तिस्तोत्रं सम्पूर्णम्